अथः निराश्रयाष्टकम्। हे नूतनम्बु धरचारुमूर्ते, हे कुन्ति पञ्च तनया वहन्ता, हे विप्रदामो दरमुक्तिदाता, निराश्रय मां जगदीश्वरख्यम्, निराश्रय मां जगदीश्वरख्यम्, निराश्रय मां जगदीश्वरख्यम्। क्षीराब्धिजावल्लभ वासुदेव, ब्रह्माण्डकारी प्रणताम्बुजाक, हे द्रौपदी दुःख समीर सर्प, निराश्रय मां जगदीश्वरख्यम्, निराश्रय मां जगदीश्वरख्यम्, निराश्रय मां जगदीश्वरख्यम्। महाप्रभु कंस दशाननारे, तापत्रयोत्तापितशीतरश्मि, अनाथ बन्धु करुणैक सिन्धु, निराश्रय मां जगदीश्वरख्यम्, निराश्रय मां जगदीश्वरख्यम्, निराश्रय मां जगदीश्वरख्यम्। हे कृष्ण हे विश्व निदान विष्णु, हे देवकी मानस कोरबिन्दु, हे नृसिंह हे हृष्टतामक देव, निराश्रय मां जगदीश्वरख्यम्, निराश्रय मां जगदीश्वरख्यम्, निराश्रय मां जगदीश्वरख्यम्। हे पीतकुशय्य धरादिदेव, हे दानव मृत्यु मुख्य निवास, हे गौतम स्त्री स्तुतिसारिणे च, निराश्रय मां जगदीश्वरख्यम्, निराश्रय मां जगदीश्वरख्यम्, निराश्रय मां जगदीश्वरख्यम्। हे गोकुल कूल रक्षण गोपीनाथ, गोपाल गोपीजन प्राणबन्धु, श्रीमद् यशोदा हृदयाब्धिचन्द्र, निराश्रय मां जगदीश्वरख्यम्, নিরাশ্রয় মাং জগদীশ রক্ষ, নিরাশ্রয় মাং জগদীশ রক্ষ। হরে মুরারে মধুকৈটভারে, গোবিন্দ গোপাল মুকুন্দ সুরে। যজ্ঞেশ নারায়ণ কৃষ্ণ বিষ্ণু, নিরাশ্রয় মাং জগদীশ রক্ষ, নিরাশ্রয় মাং জগদীশ রক্ষ, নিরাশ্রয় মাং জগদীশ রক্ষ। হে কৃষ্ণ গোবিন্দ হরে মুরারে, হে নাথ নারায়ণ বাসুদেব। বিদেহি মাহি মাহি পাপ সিন্ধু, নিরাশ্রয় মাং জগদীশ রক্ষ।